अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। अखिलभूतजन्मस्तेव भवादिनीले विविधभूतव्रातरक्षैकदीक्षे श्रुतिशते भवतु मम परस्मिन् शेमुषी भक्तिरूपा। शारीरकमीमांसा भाष्य प्रथमाध्यायस्य प्रथमपादे प्रथममधिकरणम्। तत्र अयं नवमः अनुवर्तनवर्गः। तत्र लघुसिद्धान्तभागः। आत्मा वा अरे द्रष्टव्य श्रोतव्यो मंतव्यो निदिध्यासितव्यः इत्यत्र निदिध्यासनं ध्यानं विधीयते। विधीयमानं च ध्यानं तैलदाराधारावदविच्छिन्न स्मृतिसन्ततिरूपं यद् वर्तते तत् ध्रुवा अनुस्मृतिरूपमेव भवति। ध्रुवानुस्मृतिरूपं कथं तदपि अत्र स्पष्टरूपेण उपपादितम्। वेदन उपासनं स्यात् तद्विषये श्रवणात् इत्यादि वचनादिकमुपादाय इदं ध्यानम् असकृतावर्तमेव भवति। अतः वाक्यार्थज्ञानरूपम् उपासनं न हि कुत्रापि उपपाद्यते। ध्यानस्य असकृतावर्तिरूपत्वात् उपासनात्मकं ज्ञानम् इति चेत् तत् वाक्यात् वाक्यार्थज्ञानरूपं न भवितुमर्हति। तर्हि ध्रुवानुस्मृतिः कथं भवति? ध्रुवानुस्मृतेः साधनानि यज्ञादीनि। यतोहि पूर्वपक्षिभिः ब्रह्मजिज्ञासायाः कृते पूर्ववृत्तं साधनचतुष्टयमेव किमपि वक्तव्यम्। तदपि साधनचतुष्टये रूपेण विद्यमानेनैव तद्भवितुमर्हति। मनननिदिध्यासनं तु अन्यत्रैव उपयोगाय कल्पते इति च प्रोक्तम्। अतः इदानीम् अत्र उपपादयति स्पष्टरूपेण भक्तिरूपापन्नेन ज्ञानेन एव मोक्षः केवलवाक्यार्थज्ञानेन न भवति। अतः शास्त्रं भक्तिरूपापन्नं यत् ज्ञानम् उपासनम् असकृतावर्तिरूपं तस्यैव विधानं करोति। तद् असकृतावर्तिरूपम् उपासनं भक्तिशब्देन उच्यमानं ध्रुवा अनुस्मृतिरूपं सन्ततस्मरणरूपमेव तत्। तादृशध्रुवानुस्मृतिः यद्वर्तते तत्कृते यज्ञयागादीनि नित्यनैमित्तिकादीनि च सर्वाणि कर्माणि साधनानि भवन्ति। नित्यानित्यवस्तुविवेकः शमदमादिसाधनसम्पत् मुमुक्षुत्वम् एवं तदेकमस्ति खलु। शमदमादिसाधनसम्पत्
मुमुक्षुत्वं नित्यानित्य वस्तु विवेकः उपरतिः तितिक्षा इहामूत्र फूल भोग विराग फलभोग विरागः इत्येतदेव भवितव्यम् इत्युक्तं खलु। अतः नित्यानित्य वस्तु विवेकादिरूपेण विद्यमानं यद्वर्तते तत् साधनचतुष्टयम् तत् ब्रह्मजिज्ञासायाः पूर्ववर्तं न भवति। तत्सर्वं साधनचतुष्टयादिकं निखिलमपि निदिध्यासनात् पूर्ववृत्ति भवति, उपासनादेव पूर्ववृत्ति भवति। तत् कथम् इति चेत् तदर्थम् उपपादयितुं वक्ति उपासनं ध्यानं भक्तिः साङ्गभक्तिः भक्तेः प्रकर्षः भवति चेदेव तदुपासनं दर्शनसमानाकारतां प्राप्नोति। तादृशदर्शनसमानाकारा भक्तिः इति चेत् सा स्मृतिसन्ततिः ध्रुवानुस्मृतिसन्ततिः एव भवति। ध्रुवानुस्मृतेः साधनरूपेणैव भवति कर्माणि सर्वाण्यपि नित्यनैमित्तिकप्रायश्चित्तादीनि यज्ञयागादीनि वर्णाश्रमोचितानि च निखिलानि। तत्कथमुच्यते इति चेत् तदर्थं सूत्रं प्रमाणरूपेण उद्धृत्य दर्शयति। यज्ञादिश्रुतेः अश्ववत् इति। यद्यपि विविदिषन्ति इति यज्ञादयः विविदिषोत्पत्तौ विनियुज्यन्ते तथापि तस्यैव वेदनस्य ध्यानरूपस्य अहरहरनुष्ठीयमानस्य अभ्यास आधेशाति आधेयातिशयस्य आप्रयाणादनुवर्तमानस्य ब्रह्मप्राप्तिसाधनत्वात् तदुत्पत्तये सर्वाण्याश्रमकर्माणि यावज्जीवम् अनुष्ठेयानि। यज्ञादयः विविदिषोत्पत्तौ वेत्तुमिच्छा विविदिषा विविदिषन्ति वेत्तुमिच्छन्ति कदा नित्यनैमित्तिकादिकं कुर्वन्ति चेत्। पापं मृत्युः तरितः भवति। अविद्यया मृत्युं तीर्त्वा विद्यया अमृतमश्नुते। यज्ञयागादि कर्मानुष्ठानेन पापविमोकः भवति। अपगते च पापे विद्या नाम उपासनं ब्रह्म प्रापयति नाम साक्षात्कारं कारयति इत्यर्थः। पाप निर्मोकः एव न भवति चेत् वेत्तुमिच्छा एव न भवति। यदि इदानीम् अस्मत्कृते ब्रह्म विविदिषा नास्ति तर्हि अस्मासु पापमेव अधिकरूपेण वर्तते इत्यर्थः। पापसम्बन्धात् दुःखसम्बन्धादेव हेतोः अस्मत्कृते अद्यावधि विविदिषा नोत्पन्ना। येषां कृते विविदिषा उत्पन्ना ये च अध्यात्ममार्गे प्रसरन्ति तदवलम्ब्य च परमपुरुषं विज्ञातुं प्रयतमानाः सन्तः ब्रह्मविद्यायां प्रविष्टाः भवन्ति। तेषां कृते तु मृत्युः अपगतः नाम पापादिकं दूरमभूदित्यर्थः। अतः अपगते पापे एव विविदिषा उत्पद्यते। पापापगमनं तु यज्ञादिना एव कर्मणा एव नित्यनैमित्तिकप्रायश्चित्तादिना एव। अतः
तर्हि पापविमोकः अभूत् तदानीमपि यज्ञयागादिकम् अनुतिष्ठति खलु इति चेत् नित्यनैमित्तिकादिकं कर्म करोति खलु इति चेत् तेन अभ्यासेन आधेय अतिशयः जायते। उपासने एव ब्रह्मविद्यायामेव अतिशायिता स्थितिः भवति इत्यर्थः। कदाचित् पापं न स्यात् तथापि कर्मानुष्ठानं तु कियत्पर्यन्तं कर्तव्यम्? आप्रयाणात् यावत्पर्यन्तं देहात् अस्य प्राणस्य वियोगः न भवति तावत्पर्यन्तं कर्तव्यं। तावत्पर्यन्तं करणेन किं भवति इति चेत् उपासने एव अतिशयः जायते। आधेय अतिशयः जायते इत्युक्तम्। किमर्थमिति चेत् तादृश अनुष्ठानादिष्वपि परमपुरुषस्यैव अनुसन्धानं करोति सः। यतोहि ब्रह्मज्ञानी यो वर्तते तत्कृते फलान्तरापेक्षा न भवति। धनकनकादिच्छया तु स्वर्गाद्यपेक्षयापि ब्रह्मज्ञानी यज्ञादिकं वा अन्यद्वा नानुतिष्ठति। अनुतिष्ठति चेत् उपासनाङ्गत्वेन रूपेणैव अनुतिष्ठति। एवञ्च उपासने एव तत्कृते अतिशयः जायते। आधेयातिशयं प्राप्नोति इत्यर्थः। अतः विविदिषन्ति यज्ञादयः विविदिषोत्पत्तौ यद्यपि विनियुज्यन्ते तथापि तस्यैव वेदनस्य ध्यानरूपस्य अहरहरनुष्ठीयमानस्य अभ्यासाधेयातिशयस्य आप्रयाणात् अनुवर्तमानस्य प्रत्यहम् उपासनं करोति। उपासनमपि तत् अहरहर अनुष्ठीयमानम्। यज्ञादयः अपि अहरहम् अनुतिष्ठति। वेदनस्य आधेयातिशयः जायते अनेन। अतः आप्रयाणात् अनुवर्तमानस्य ब्रह्मप्राप्तिसाधनत्वमेव। अतः यज्ञादयः अश्ववत् आप्रयाणम् अनुवर्तनीया एव इति स्पष्टरूपेण ज्ञायते। अतः यतः ब्रह्मप्राप्तिसाधनत्वात् तदुत्पत्तये सर्वाण्याश्रमकर्माणि यावज्जीवमनुष्ठेयानि सर्वाण्यपि आश्रमविहितानि वर्णोचितानि च निखिलानि कर्माणि अवश्यमेव अनुष्ठेयानि। तत्कुत्र प्रोक्तम्? ब्रह्मसूत्रे एव। आप्रयाणात् तत्रापि हि दृष्टम् अग्निहोत्रादि तत्कार्यायैव तद्दर्शनात् सहकारित्वेन च इति सूत्रत्रयम्। आप्रयाणाद् अनुवर्तनीयम्। कुतः? तत्रापि हि दृष्टम्। एवमेव तत्र पूर्वाचार्याणां च सर्वेषाम् अनुष्ठाने दृष्टम्। सर्वे एवमेव कुर्वन्ति। एवमेव श्रुतिस्मृत्यादिकमपि उपपादयन्ति। अतः कर्तव्यम्। एवम् अग्निहोत्रादिकं कार्याय एव अकार्याय न। कर्तव्यत्वेन रूपेणैव विहितम् अग्निहोत्रादिकम्। अकर्तव्यत्वेन रूपेण न। तद्दर्शनात् तद्विषये श्रुतिप्रमाणस्य विद्यमानत्वात्। एवं कदाचित् मनसि भावः न भवति। पूर्णरूपेण अहं ब्रह्मज्ञानी एव इत्येवं रूपेण निर्णयोऽपि वर्तते। तर्हि अपि अनुष्ठेयमेव। कथमनुष्ठेयमिति चेत् सहकारित्वेन। यद्यपि मुख्यरूपेण न, परन्तु ब्रह्मविद्यायै सहकारित्वेन रूपेण नित्यनैमित्तिकार्यम् अनुष्ठेयम्। नाम
नित्यनैमित्तिकानि कञ्च निखिलं कर्म ब्रह्मविद्यायै विरोधी न प्रत्युत अनुकूला एव। अतः तदनुष्ठेयम् सहकारित्वेन वा अनुष्ठेयम्। वाक्यकारश्च ध्रुवानुस्मृतेः विवाक विवेकादिभ्यः एव निष्पत्तिमाः। ध्रुवानुस्मृतिः कथं भवति? यत् यज्ञादिना इत्युक्तं खलु। यत् वाक्यकारः तद्विषये स्वकीया विचारधारा अन्यरीत्या यच्छति। किमिति? तल्लब्धिः विवेक विमोक अभ्यास क्रिया कल्याणानवसादानुद्धर्षेभ्यः संभवात् दर्शनाच्च। तल्लब्धिः ध्रुवानुस्मृति लब्धिः इत्यर्थः। ध्रुवानुस्मृति प्राप्तिः विवेकादिभ्यः विवेक विमोक अभ्यासः क्रिया कल्याणम् अनवसादः अनुद्धर्षः इति। विवेकादिभ्यः ध्रुवानुस्मृतिः कथं भवति? यद् विवेकादीनां स्वरूपं यदि वयं जानीमः तदानीं विवेकादिभ्यः एव तद् भवति इत्येतत् स्पष्टरूपेण अवगत्य उपपादयितुं शक्नुमः। तदिदानीम् एकैकस्यापि स्वरूपम् उपपादयति। किं नाम विवेकः, किं नाम विमोकः इत्यादि। विवेकः नाम विवेकादीनां स्वरूपमाह। जात्याश्रय निमित्तादुष्टादन्नात् कायशुद्धिर्विवेकः। ध्रुवानुस्मृतिः निश्चित ऐककण्ठ्यरूपेण परमपुरुषस्य सततम् अनुसन्धानम्। निश्चितरूपेण अनुसंधान वो किसको होगा? यह विवेकी तस्मै भवति। विवेकी कहा? यह दुष्टम अन्नम न भुंक्ते सह विवेकी। तर्हि दुष्टात् अन्नात् कायम् अशुद्धं भवति, शरीरमेव अशुद्धं भवति। साधनस्य आश्रयस्थानमिदम्। यदि विवेकः नास्ति, अविवेकेन यदा कदापि यत्किमपि समुपलब्धं किमपि खादति, नाम दोषदूषितं खादति। दोषदूषित खादनेन ध्रुव अनुस्मृतिः न भवति। क्यों हमारे लिए भगवान को हम बारंबार याद करेंगे तो भी, बैठेंगे तो भी, ध्यान करेंगे तो भी भगवान का अनुसंधान सतत नहीं होता है?
तो हमारे में काय शुद्धि नहीं है, स्पष्ट है। काय शुद्धि क्यों नहीं है? कायम दूषितम, शरीरम दूषितम, शरीरस्य दोषस्य कृते मूलं किं? शरीरं यस्माद् वर्धते, आहाराद् वर्धते, तद् आहारं शुद्धं नास्ति, दोषदूषितं वर्तते। अतः दोषदूषितमन्नं न भोक्तव्यं। यातयामं गतरसं पूती पर्युषितम् इत्यादि किमपि न भोक्तव्यं, दोषदूषितत्वात्। न केवलं तवे तदेव दोषः, पवित्रम् अन्नं भोक्तव्यम्। पवित्र अन्न भोजने सत्येव सत्वगुणवृद्ध्या सततम् अनुसन्धानं कर्तुं योग्यरूपेण ध्रुव अनुस्मृत्यादिकम् अवाप्तुं शक्नोति, अन्यथा न। अतः कायशुद्धिः परमप्रधानः, साधन सप्तक मध्ये सर्वप्रथमः। दोषदूषितात् अन्नात् शरीरस्य परिरक्षणमेव न भवेत्। अतः ध्यानं तु मानसिकं कार्यं यद्यपि बुद्ध्या मनसा अनुसन्धानं खलु, तत्र कायस्य आवश्यकता अस्ति। अतः दोषदूषितमन्नं न भोक्तव्यं, न स्वीकर्तव्यं। कायशुद्धिः एव विवेकः। अदुष्टात् अन्नात् कायशुद्धिः, दुष्टमन्नं न, पवित्रमन्नं। पवित्रता तत्पूर्वं शुद्धिः, योग्यता, ध्रुव अनुस्मृति, स्मृतेः कृते साधनरूपेण विद्यमानम् अन्नम् इति चेत् तत्तादृशमन्नं सात्विकमेव अन्नं भवितुमर्हति। रजस्तमो विरहितमन्नमेव भवति। अतः आहारे नियमः अपेक्षितः। सत्व भिन्न गुण संबंध रहितमेव अन्नम् अस्माकं सविधे भवेत्। तथापि दोषादिकम् आयान्ति। रसपूरितमेव योग्यमेव लशुनादि व्यवहितमेव विरहितमेव अन्नं पवित्ररूपेणैव निर्मातं, तथापि कदाचित् दर्शनदोषादिकम् आयान्ति, तदपि न भवेत्। नजर नहीं होनी चाहिए। अतः निर्मितम् अन्नं शुद्धं वर्तते चेदपि तदुपरि सम्पतित दृष्टिदोषादि निवारणं भगवदर्पणेन भवति, भगवन्निवेदनेन भवति, भगवत्प्रसादेन भवति। अतः भगवत्प्रसादः भगवत्कटाक्षवीक्षितः एव अन्नविशेषः अस्माभिः उपादेयः, येन सत्त्वगुणवृद्धिः भवति, विवेकः परिरक्षितो भवति। अतएव अन्नादि निर्माण विषये सत्वगुण परिपूर्णं भवितव्यं। तदर्थम् उपयुज्यमानं सर्वं शाकमूलादिकं निखिलमपि योग्यं भवितव्यं। यस्य अन्नस्य निर्माणार्थम् उपयुज्यमानं जलादिकं वर्तते तदपि पवित्रं, योग्यं, शुद्धं, दोषादिरहितं भवितव्यं। रसपूर्णं भवितव्यं। सत्वपूर्ण क्षेत्रात् समागतं भवेत्। अतः गंगादिजलं वा सरिदादिजलं वा कूपादिजलं वा तत्तादृशमेव पूर्णरूपेण भूम्ना परिपूर्णरूपेण शुद्धं कृत्वा अस्मत्कृते योग्यरूपेण सम्पादितं जलमेव उपयोक्तव्यम्। तत्परिरक्षणार्थमेव कदाचित् देशान्तरे जलाद्युपलब्धिर्नास्ति चेत् दुग्धादिना वा पाकः, कदाचित्
नारिकेलजलादिना वा पाकः इत्यादयोऽपि प्रथा विशेषाः सम्प्रदाये समागताः। न तु तत्र केवलं तस्य हस्तात् न खातव्यम् अन्यस्य हस्तात् नोपादेयम् इत्याकारक नीच भावनया न। ध्रुवानुस्मृतेः कारणभूत काय शुद्धि परिरक्षणार्थमेव अयम् आहार नियमः। सः प्रधानः, सः पारम्परिकः अपि परिरक्ष्यते। पारम्परिकपरिरक्षा भवति चेत् तादृश ध्रुवानुस्मृत्या विद्यमानः पुरुषः विवेकादिसहितः उपदिशति चेत् यादृशः प्रभावो भवति। तादृशः प्रभावः अशुद्धः कदाचित् कायादिदोषरहितः दोषसहितः उपदिशति चेत् न भवति। अतः परम्परायाः अपि विवेकादिपरिरक्षणे अपेक्षा वर्तते। अतः विवेकादीनां विवेकविमोकादीनां च सर्वेषां साधनसप्तकानां परिरक्षणं पारम्परिकरूपेण अपि क्रियते। परंपराया तत्परिरक्षन्ति इत्यर्थः। बोलते हैं ना, हमारे 3 पीढ़ी हो गया, कहीं कभी कभा कदा कभा कदापि बाहर खाने का विषय ही नहीं, स्वयं पाकिनः। तत्सर्वं विवेकार्थमेव, कायशुद्ध्यर्थमेव। कायशुद्ध्या ध्रुवानुस्मृतेः उपकरणरूपेण। ध्रुवानुस्मृतिरेव नास्ति चेत्, स्मरणमेव नास्ति चेत्, ध्यानमेव नास्ति चेत्, तदेव न करोति चेत् यत्र क्वापि भोक्तुमर्हति। परन्तु केवलम् आचारव्यवहारः अपि न भवेत्। केवलं सदाचारः एव मया परिरक्ष्यते, तेन साध्यं यत् अनुस्मृत्यादिकं वर्तते, भगवदनुसन्धानादिकं ध्यानोपासनादिकं वर्तते, तदेव न क्रियते चेत् साध्यमेव नास्ति, केवलं साधने भवामः। अतः विवेकादीनां स्वरूप उपपादनवेलायां प्रायः वयं किं जानीमः विवेकः इति चेत् बुद्ध्या उपकल्प्यमानः कश्चन विशेषः इति जानीमः। बुद्ध्या उपकल्प्यमान एव, परन्तु बुद्ध्या उपकल्प्य अदुष्टात् अन्नात् कायशुद्ध्यर्थं बुद्ध्या उपकल्प्यमानः कश्चन बुद्धिविशेषः। अतएव ते स्वतः एव बुद्ध्या दृढाः भवन्ति, नहि तो नहि। नाम उपवासः चेत् उपवासः एव भवतु, चिन्ता नास्ति, परन्तु न खातव्यम्। अतएव येन यस्मात् कस्माच्चिदपि अन्नात् ते आकृष्टाः एव न भवन्ति। अतः जात्याश्रय निमित्तात् अदुष्टात् अन्नात् कायशुद्धिः विवेकः। तत्र प्रमाणं किम् इति चेत् आहारशुद्धौ सत्त्वशुद्धिः, सत्त्वशुद्धौ ध्रुवा स्मृतिः, स्मृतिलम्भे सर्वग्रन्थीनां विप्रमोकः मोकः मोक्षः विशेषेण मोक्षः। विशेषेण मोक्षः कस्मात् भवति? ग्रंथि विमोकः। गांठ संसारेण सह विद्यमानः, प्रपंचेन सह, प्रकृत्या सह, पत्नी पुत्रादिभ्यः सह, आश्रमादिभ्यः सह, प्रशिष्येभ्यः सह विद्यमानः ग्रंथिः, धनकनकादिभिः सह विद्यमानः ग्रंथिविशेषः, तस्य विमोकः। तस्य विमोकः कदा भवति? ध्यानेन भवति, स्मृत्या भवति, अनुस्मृत्या भवति, संतत अनुस्मृत्या भवति। संतत अनुस्मृतिः भगवतः भवति चेत् भगवद् भिन्न प्रपंच विषय वैराग्यमेव आयाति। भगवद् भिन्न प्रपंच विषय वैराग्यं यस्य वर्तते स एव सतत अनुसंधानं भगवतः कर्तुमर्हति, नान्यः। अतः स्मृतिलम्भे एव ग्रन्थीनां विमोकः।
स्मृतेः लम्भः इति चेत् प्राप्तिः आलम्बनं पूर्णरूपेण ग्रहणं भवितव्यम्। सार्वकालिकं तैलधारावद् अविच्छिन्न स्मृतिसन्तानं भवेत्। तत् कदा भवति? सत्त्वशुद्धिः अस्ति चेदेव भवति। यावत्कालं सत्त्वशुद्धिर्वर्तते तावत्कालं भवति। पूर्णं दिनं सत्त्वं शुद्धं चेत् पूर्णं दिनम् अनुसन्धातुं शक्नोति। अतः सत्त्वशुद्धौ एव ध्रुवा स्मृतिः, निश्चिता अचला स्मृतिः। अस्माकं तु ध्रुवा स्मृतिर्नास्ति इदानीम्, अध्रुवा स्मृतिः, शिथिला स्मृतिः। कदाचित् प्रातः किञ्चित् कालपर्यन्तं पूजादिकं विधाय भगवदनुसन्धानं कुर्मः इव नटामः। झटिति अनन्तरकाले एव तस्मात् विरहिताः भवामः। परन्तु नटनं कुर्वन्तः एव क्रमेण ध्रुवानुस्मृतिपथं यदि प्रविशामः तर्हि भगवदनुग्रहः भवति। अतः अध्रुवा स्मृतिः एव अस्ति, ध्रुवा स्मृतिः नास्ति। ध्रुवा स्मृतिः किमर्थं नास्ति इति चेत् सत्त्वशुद्धिर्नास्ति। सत्त्वम् अस्ति इति वयं चिन्तयामः, विद्यमानं सत्त्वं शुद्धं सत्त्वं भवितव्यं। मलिनं सत्त्वं न कार्याय भवति। सत्त्वस्य मालिन्यं किम् इति चेत् रजस्तमोभ्यां सहितमेव सत्त्वस्य मालिन्यं। रजोरहितं सत्त्वं तमोरहितं सत्त्वं कदाचित् अस्मासु जागृतं भवति। शुद्धसत्त्वं न भवत्येव, भवतीव आभाति। तादृशशुद्धसत्त्वम् आयाति चेदेव ध्रुवानुस्मृतिः भवति। शुद्धसत्त्वं कथं भवति इति चेत् आहारशुद्ध्या एव। अतः आहारशुद्धौ सत्त्वशुद्धिः। कथम् इति चेत् अस्माकं भिन्न भिन्न रजस्तमो विशिष्ट आहारादि सेवनेन निद्रा आलस्यम् इत्यादिकमेव भवति। तेन स्मृतिः एव सततं भवितुं नार्हति, यतोहि सत्त्वगुणं नास्ति। नाम ध्यानं कर्तुमेव इच्छा न भवति। आज नहीं कल करेंगे, कल नहीं परसों करेंगे, परसों नहीं शाम को, कैसे भी है ना, उत्सव है, हरिनवमी है, तदानीं कुर्मः। पूरा दिन एकादशी है, उस दिन पूरा भगवान का ध्यान करेंगे, ऐसा उसको आगे दबाते ही रहेंगे। अग्रे सारयामः वारं वारं ध्यानादिकमायाति चेत्। अभी तो करने का काम ये है, ध्यान नहीं। इत्येवं रूपेण विचिन्त्य ध्यानादिकं परित्यज्य, मानसी पूजादिकं परित्यज्य व्यवहारादिषु प्रविष्टाः सन्तः सततं एषापि भक्ति एव खलु इत्येवं रूपेण तत्रापि कुबुद्ध्या अस्माकं बुद्ध्या एव तत् परिकल्पनादिकं कृत्वा तद्विरहिताः भवामः। अतः तत्र कारणं किं, मूलं किम् इति चेत् अस्माकम् अन्ने एव दोषः। अतः सत्त्वपूर्णम् अन्नं, दोषरहितम् अन्नम्। अत एव उक्तं तत्र अन्ने आश्रयदोषः अपि न भवेत्, जातिदोषः अपि न भवेत्। जात्याश्रय निमित्तात् अदुष्टात् अन्नात् कायशुद्धिः इति वदति। किमर्थम् अन्य जातीयानां परस्तात् अन्नादिकं स्वीकृत्य न भोक्तव्यम् इति वदति चेत् तत्र दोषः भवति, जातिदोषः आयाति। जातिदोषः कथं भवति? तत्रापि विज्ञानमस्ति। एकः शोषुच्यमानः वर्तते, तस्मात् अन्नमायाति चेत् तदन्ने शोक एव भवति।
शोकपूरितम् अन्नं भुञ्जामहे चेत् अस्मासु अपि शोक एव भवति। विनिन्दितं गर्हितं तुच्छीकृतं दातुम् इच्छा नास्ति तथापि दत्तं तादृश अन्नभोजनेन अस्मासु सः दोषः अत्र समायाति। अतः सत्त्वगुणपरिपूर्तिः न भवति। आश्रयदोषः अपि पाकालये एतस्मिन् स्थाने एव शुद्धे स्थाने निर्मितमेव अन्नं भोक्तव्यम्। अन्यथा काननेपि कुत्रापि यत्र यत्र क्वापि पाकादिकं कृत्वापि भोक्तुं शक्यते। किं बात्रूम् मध्ये अन्नादिकं पक्वं कृत्वा भोक्तुं शक्यते वा? न, स तु शौचालयः, तत्र न भवितुमर्हति। गृहस्य बहिस्तादपि न भवितुमर्हति। गृहस्य अन्तः अपि सर्वे यत्र उपविशन्ति, सर्वे आयान्ति गच्छन्ति च, गमनागमनादिकं वर्तते, तत्रापि पाकादिकं विनिर्माय न भोक्तव्यम्। यतोहि गमनागमनादिना तेषाम् अन्यत्र अन्यत्र गमनादिकं कृत्वा समायान्ति, तच्चरण तेषां पादस्पर्शेन तत्र धूल्यादयः समायान्ति। यदि तद्धूल्यादिकं भागवतस्य भवेत् तदानीं क्लेशो नास्ति। कः भागवतः किम् इति कथं जानीमः? अतः तादृशदोषादिकं समायाति चेत् तद्दोषदूषितमन्नं सत्त्व उद्भावकं न भवति। सत्त्वोद्भावितमेव अन्नं भगवत्कृते अर्पणीयं, तदेव प्रसादरूपेण उपादेयम्। अतः बोलते हैं ना, भगवान यहाँ किया हुआ भगवान प्रसाद भगवान को चढ़ नहीं सकता है, ऐसा बोले। आप जहां कहाँ भी करके उसको भगवान को चढ़ाओ ऐसा बोलेंगे तो नहीं चलेगा। तदर्थम शुद्धम पाकालयम योग्यम पवित्रीकृतमेव भवितव्यम्। अतः आश्रय दोषः अपि न भवेत् तत्र। अदुष्टात् आश्रय दोष रहितात् जाति दोष रहितात् अन्नात् कायस्य शरीरस्य शुद्धिः एव विवेकः। तदर्थम् इदम् अत्यन्तम् उत्कृष्टं योग्यं प्रमाणवचनं छान्दोग्योपनिषद्वचनम्। आहार शुद्धौ सत्त्वशुद्धिः, सत्त्वशुद्धौ ध्रुवा स्मृतिः, स्मृतिलम्भे सर्वग्रन्थीनां विप्रमोकः। अतः अध्यात्ममार्गिणां कृते आहार शुद्धिः एव सर्वप्रथमा, विवेकः एव प्रथमं साधनम्। अन्यथा ध्रुवानुस्मृतिः एव न भवति। द्वितीयं साधनं विमोकः। विमोको नाम अनभिष्वङ्गः। काम इच्छा, इच्छायां संगः न भवेत्। असंगः, अभीतः संगः न भवेत्, तदेव अनभिष्वङ्गः इत्युक्तम्। संगाभावः, अभिसंगाभावः। क्योंकि इच्छा एक बार मन में आ गया तो उसको कैसे भी अड़पने का एक योजना बन जाता है। वो अड़पने का योजना ऐसा बनता है कि हमारे बुद्धि से ही उसको चातुर्य से एक रास्ता ढूंढ लेते हैं। अतः तत्र काम अनभिष्वङ्गः विमोकः कथमपि न भवेत्। भवति चेत् एतत् शुद्धं भवितुमर्हति, एतत् शुद्धं भवितुमर्हति इत्येवं रूपेण सर्वत्रापि विकल्पः आयाति। यद्यपि शुद्धं नास्ति परन्तु अस्माकीनैः एतादृशस्थले एवं रीत्या उपात्तमासीत्, अतः तत् शुद्धरूपेण स्वीकर्तुं शक्यते। आपणादागतं तथापि दुग्धनिर्मितं चेत् आपणादागतं तेन पाकः कृतः चेदपि चलति। दुग्धनिर्मितम् इत्यत्र किं प्रमाणं? जलं मिश्रितमेव न इति कथमुच्यते? किम् अस्मत् पुरस्तात् तेन पाकः निर्मितः वा? न। अतः
तत्र कामना अधिका भवति चेत् एवं रूपेण विभिन्न मार्गादिकं वयम् अन्विष्य अन्विष्य योजयामः। अतः काम अनभिष्वङ्गः एकः। काम अनभिष्वङ्गः सत्त्वगुणं वर्धयति, इच्छा एव नास्ति तत्कृते। अतः स्वीकर्तव्यं चेत् एतावदेव, एतादृशमेव, इत्थमेव इति निर्णयो वर्तते। तदानीं तत्कृते कामादिकं किमपि कर्तुं न शक्नोति। अतः कामसु अधिकः आसक्तिविशेषः न भवेत्। कामना भवति चेत् शान्तिर्न भवति, अशान्तिः। कामना वर्तते चेत् शान्तिर्न भवति, अशान्तिरेव। किमर्थमिति चेत् वचनमेव वर्तते शान्त उपासीता। उपासनमिति चेत् शान्तिरस्ति चेदेव भवति, अशान्तः चेत् उपासनं न भवति। किमर्थमिति अशान्तस्य कुतः सुखम् इति स्पष्टं वाक्यं। सुखी एव खलु उपासनं कर्तुं शक्नोति, शान्तः एव खलु सुखी भवितुमर्हति। अतः अशान्तिः न भवेत् खलु। अशान्तिः तत्कृते एव भवति यस्य यत्कृते कामना नास्ति। कामना नास्ति चेत् सर्वथा कामना नापेक्षा इति न, कामसु अभिष्वङ्गः न भवेत्, अधिका आसक्तिः। तदानीं कथमपि नियमात् उल्लङ्घनं करोति। अतः एवं तृतीयं साधनं साधनसप्तकमध्ये यस्माच्च ध्रुवानुस्मृतिः भवति तत्तु अभ्यासः। अभ्यासः नास्ति चेत् ध्रुवानुस्मृतिः न भवत्येव। अतः एव नित्यं पूजनं कर्तव्यं, नित्यं पञ्चवारं मानसिक आराधनं कर्तव्यम् इत्यादिरूपेण उच्यते। तदेव श्री पाञ्चरात्रादिषु मानसयागः इत्युच्यते। यागः नाम यजनं, पूजनं, यजपूजायां मनसा परमपुरुषस्य आराधनं, मानसिक आराधनं। तन्मानसिक आराधनं सततं यः कर्तुं शक्नोति स एव ध्रुव अनुस्मृतिं प्राप्तुं शक्नोति। अतः मानसिक आराधनं कदापि न विस्मर्तव्यं, न त्यक्तव्यं। तत्र वृद्धिर्भवेत्, क्षीणता न भवेत्। इदानीं समयः अतीतः, भोजन समयः अतिक्रान्तः, भोजनात् प्राक् मानसाराधनं कर्तव्यं, समयो नास्ति, अतः क्षणद्वयं मानसीपूजां कृत्वा आगच्छामि इति वदन्ति। अतः ध्रुवानुस्मृतिः अभवति। तत्तु भगवद् आराधनार्थं कृता मानसी पूजा न, भोजनार्थं कृता मानसी पूजा भवति। अतः मानस आराधनादिकमपि सततं भवितव्यं, तदपि वारं वारं भवितव्यम्। अतः वारं वारं प्रतिनित्यम् आराधनं, प्रातः मध्याह्ने सायम् इत्यादि रूपेण। अत एव सायं प्रातः मंदिरं गन्तव्यम् अन्वगाः इत्यादि रूपेण उपपाद्यते। तो क्यों बार बार मंदिर जाना, क्यों बार बार घर में भी मंदिर में पूजा करना? सुबह कर दिया आरती, शाम को क्यों बाहर जाएंगे कहाँ भी घूमने इत्यादि रूपेण अपि व्यवहारादिकं भवति। अतः ध्रुवानुस्मृतिः अपेक्षिता चेत् तदर्थं सततम् अनुसन्धानम्, अनुसन्धानस्य अभ्यासः कार्यः। पुनः पुनः संशीलनम्, आरम्भण संशीलनम्। ध्यानम् अभूत् चेत् पुनः ध्यानस्य आरम्भः एव कार्यः। वयं मानसी पूजायाः आरम्भं न कुर्मः, अन्तं कुर्मः। मानसी पूजायाः आरम्भण संशीलनं, संशीलनम् इत्यस्य शब्दस्य स्वभावः इत्यर्थः।
शीलः स्वभावः ध्यान आरंभस्य सतत संस्मरणस्य आरंभण स्वभावः भवेत्। आरंभण स्वभावः इति चेत् आरब्धम् अन्तपर्यन्तं वितिष्ठते, कदा उत्तिष्ठति इत्येव न ज्ञायते। कदा इति चेत् यदा तस्य मनः तस्मात् छिन्नं भवति, बहिरायाति, तदानीमेव खलु। अतः तत् सततं भवेत्, तादृशच्छेदः न भवेत्। अत एव साधूनां निवासादि परिक्रमादिकं यद्भवते पर्यावरणादिकं तत्र शान्तस्थितिः रक्षणीया, यतोहि तेषां ध्यानादिषु विच्छेदः न भवेत्। यतोहि ते वारं वारं सततं ध्यानादिष्वेव रताः भवन्ति। અહીંયા સાધુ આશ્રમનો માર્ગ છે, અહીંયા કોઈને જાવું નહીં, મૌન રાખવું છે, એવું રખે। किमर्थमिति चेत् सततं तेषाम् अनुध्यानादिषु प्रवेशस्य विद्यमानत्वात्। अतः पुनः पुनः अभ्यासः, आरम्भणसंशीलनं तदेव अभ्यासः। तादृश अभ्यासः एव तत्र ध्रुव अनुस्मृतेः कारणं भवति। किन्नाम अभ्यासः? अभ्यासस्य विषये कुत्र प्रमाणम् इति चेत् सदा तद्भावभावितः। गीतावचनमेव वदति, सदा तस्य परमपुरुषस्य परब्रह्मतत्त्वस्य भावमेव पूर्णरूपेण दिव्यमङ्गलविग्रहस्य तस्य अनुसन्धानमेव यः कुर्वाणः भवति, तत्तादृशस्य कृते एव परमपुरुषस्य भक्तिप्रकर्षेण दर्शनसमानाकारः, समानाकारतायाः स्तरः समुपलब्धो भवति। सदा तद्भावभावितः एव मोक्षार्हः। सदा तद्भावभावना सतत अभ्यासशीलस्य कृते एव भवति। अतः सततम् अभ्यासः आरम्भणस्वभावः इत्यर्थः। विद्यायाः अभ्यासः इत्येतस्मिन् विषयेपि तदेव उच्यते। सर्वदा आरम्भणसंशीलनम्, आरम्भणस्वभावः। क्या कर रहे हैं? मैं पढ़ रहा हूँ। क्या कर रहे हैं? मैं पढ़ रहा हूँ। पढ़ने का आरंभ कर रहा हूँ। तत्तादृशस्य कृते एव विद्या अधीना भवति। अतः यस्य आरम्भणसंशीलनं तत्कृते एव ध्रुव अनुस्मृतिः भवितुमर्हति। अतः तदपि एकं साधनं। विवेक विमोक अभ्यास अनन्तरं क्रिया। क्रियायाः पूर्वं क्रिया तत्कृते वक्ति। पंचमहायज्ञाद्यनुष्ठानं शक्तितः क्रिया। क्रिया नाम यज्ञानुष्ठानं। पंचमहायज्ञानाम् अनुष्ठानं। देवयज्ञः, ऋषियज्ञः, पितृयज्ञः, भूतयज्ञः और एक देवयज्ञः, पितृयज्ञः, ऋषियज्ञः, देव पंचऋणम् इत्युच्यते। देवऋणं, ऋषिऋणं, पितृऋणं, भूतऋणम्। अतः भूतयज्ञः कार्यः। ब्रह्मयज्ञः ब्रह्मऋणम्। ब्रह्मयज्ञः इति चेत् वेदाध्ययनं। ब्रह्म वेदः परमपुरुषः परं ब्रह्म यस्मात् प्रतिपाद्यो भवति सः वेदः। तस्य अनुसन्धानं सततं। वेदः पुराणानि इतिहासादीनि परम्परायां
आचार्य प्रवरादिभिः अनुगृहीतानि सर्वाण्यपि ग्रंथरत्न विशेष रूपेण विद्यमानानि सर्वाण्यपि अस्माभिः अनुसन्धेयानि। सः ब्रह्मयज्ञः, देवयज्ञः देव आराधनम्, ऋषियज्ञः अध्ययनं वेदस्य, एवं पितृयज्ञः पितॄणां कृते श्राद्धादीनां च क्रमेण यद्विहितं कर्तव्यम् इत्येवं रूपेण उच्यते तत्। एवं भूतयज्ञः अस्माकं परितः भूतरूपेण विद्यमानानि यानि वर्तन्ते तेषां कृते आराधनं, तेषां कृते द्रव्यत्यागः, पशु वृक्ष महीरुहाणां च परिपालनं यद्वर्तते तत्सर्वं, तेषां विनाशादिषु प्रवृत्तिः न भवेत्, तेषां पोषणादिषु प्रवृत्तिः भवेत्। तरुगुल्मलतादीनां विषये प्रीतिविशेषः भवेत्। अतः परितः विद्यमान तिर्यग्जन्तूनां कृते अपि अस्माभिः किञ्चिदिव अस्मत्परस्तात् पोषणादिकम् उपचारादिकं कर्तव्यम्, अन्नादिकं देयम्, गोपरिपालनादिकं सर्वमपि तदर्थमेव क्रियते। अतः शक्तितः पंचमहायज्ञाद्यनुष्ठानं यथा सामर्थ्यं, शक्तिम् अनतिक्रम्य, सामर्थ्यम् अनतिक्रम्य, अहं भूतयज्ञमेव करोमि इत्येवं रूपेण लक्षाधिकं गोसंरक्षणं करोति चेत् तत्पृष्ठतः एव गन्तव्यम्, अन्यत् किमपि कर्तुं न शक्यते, तत्कार्यमेव भवति। अहं केवलं सहस्रशः मन्दिरादिकमेव निर्मिमामि, तदेव करोमि चेत् तदेव कर्तव्यम्। शक्तितः अनुष्ठानं यावत् शक्यं तावत्, नाम यावत् सामर्थ्यमस्ति तथापि न करोति तदानीं तत्र औदासीन्यं वा कारणं दोषः आयाति। अतः शक्तितः महायज्ञाद्यनुष्ठानमेव क्रियावानेष ब्रह्मविदां वरिष्ठः। क्रियायां प्रवृत्तिर्नास्ति सः ब्रह्मविदेव भवितुं नार्हति, नाम ध्रुवा अनुस्मृतिः तत्कृते न सिद्ध्यति इत्यर्थः। क्रियाकलापादिषु, भगवद आराधनादिषु, ऋषियज्ञादिषु, अतिथिपूजनादिषु, भागवत सेवादिषु यस्य प्रवृत्तिः नास्ति तस्माद् उदासीनो भवति, तत्कृते ब्रह्म अनुसंधान सिद्धिर्न भवति। अतएव वैष्णवानां कृते विशिष्टरूपेण एषः क्रमः परम्परायामेव आयोजितः। ध्यानं सिद्धं भवति वा न वा, ध्यानसिद्ध्यर्थं पूर्वभाविरूपेण यत् सेवादिकं, देवता आराधनादिकं, पितृयज्ञादिकम्, अतिथिसेवनादिकं, भूतयज्ञादिकं कर्तव्यं तत् करोतु। कुर्वन्नेव मृत्युतरणं भूत्वा विद्यायै अधिकारी भवति, उपासनाधिकारी भवति। अतः शक्तितः महायज्ञाद्यनुष्ठानं करोति चेत् तादृशक्रियादिषु पूर्णरूपेण यः स्वां समर्प्य भगवदाराधनरूपेणैव तत्सर्वम् अनुतिष्ठति स एव ब्रह्मविदां मध्ये वरिष्ठः, ज्येष्ठः, प्रकृष्टः भवति। तमेतं वेद अनुवचनेन ब्राह्मणा विविदिशन्ति यज्ञेन दानेन तपसा नाशकेन। अपरमपि एकं प्रमाणं दर्शयति, उपनिषद्गतं वाक्यं बृहदारण्यकोपनिषदि। ब्राह्मणः तं एतं परं ब्रह्मतत्त्वं परमपुरुषम् अनुवचनेन वेद। वचनम् अनुवचनम्,
केवलम् एकवारं वेदस्य पाठः कृतः चेत् तेन किमपि न भवति, किमपि न भवति। किमपि एकवारं पारायणं कृतं तेन मयापि वचनामृतम् अधीतम् इति वक्तुं न शक्यते। अनुवचनं भवितव्यं तत्र वेदस्य उपनिषदां गीतायाश्च अनुदिनं वचनम् अनुसृत्य अनुसृत्य वचनं सततं वचनं तादृशरूपेणैव ये वेत्तुम् इच्छन्ति विविदिशन्ति। केवलम् अनुवचनेन न, यज्ञेन दानेन तपसा तत् सर्वत्रापि अनाशकेन इत्यन्वयः। अनाशकेन यज्ञेन, अनाशकेन दानेन, अनाशकेन तपसा। मया 5 दिनं तपः आचरितं, मया 15 दिनानि दानं कृतं इति एकवारम् अनुतिष्ठति चेन्न यज्ञेन, यज्ञादिकं तु 10 दिनपर्यन्तं तु अनुष्ठितं खलु इति न नित्ययज्ञः कार्यः। अनाशकेन यज्ञेन नाश एव न भवेत् यज्ञस्य, अनुदिनं कुर्यात्। अनाशकेन यज्ञेन, अनाशकेन आराधनेन, अनाशकेन नित्यनैमित्तिकप्रायश्चित्तादिकर्मणा इत्यर्थः। यज्ञेन दानेन तपसा अनाशकेन ब्राह्मणाः विविदिशन्ति इत्युक्तत्वात् क्रिया तु पूर्णरूपेण एतस्मिन् ओतप्रोतं भवेत्, स एव ध्रुवानुस्मृतिं प्राप्तुं शक्नोति। ध्रुवानुस्मृत्यर्थं क्रिया या वर्तते, क्रिया समुदयः सः प्रधानः। क्रिया कल्याण अनवसाद अनुद्धर्षाः एते अन्यत्रयं तेषां विषये अग्रिमे वर्गे आलोकयामः। पारायणं कुर्वन्तु।